आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ओम ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ओम ह्रां ह्रीं ह्रूं ह्रः फट् स्वाहा। ओम ऋद्धये नमः। ओम ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ओम नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ओम ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ओम ह्रां ह्रीं ह्रूं ह्रः फट् स्वाहा। ओम ऋद्धये नमः। ओम ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ओम नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ओम ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ओम ह्रां ह्रीं ह्रूं ह्रः फट् स्वाहा। ओम ऋद्धये नमः। ओम ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ओम नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ओम ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ओम ह्रां ह्रीं ह्रूं ह्रः फट् स्वाहा। ओम ऋद्धये नमः। ओम ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ओम नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ओम ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ओम ह्रां ह्रीं ह्रूं ह्रः फट् स्वाहा। ओम ऋद्धये नमः। ओम ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ओम नमो भगवते जययक्षाय
ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय
ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय
ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय
ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो संभिन्नसुदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय
ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा। आस्तां तवस्तव नमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। ॐ ह्रीं अर्हं नमो अरहन्ताणं नमो सम्भिन्नसोदाराणं झौं झौं नमः स्वाहा। ॐ ह्रां ह्रीं ह्रूं रः फट् स्वाहा। ॐ ऋद्धये नमः। ॐ ह्रीं श्रीं क्रों झ्रीं रः रः हं ह नमः स्वाहा। ॐ नमो भगवते जययक्षाय ह्रीं हुं नमः स्वाहा।